శ్రీ మయూర కవి విరచిత సూర్యశతకం. అశ్వవర్ణనం 44వ శ్లోకం నుంచి. రక్షంత్వక్షుణ్ణ హేమోపలపటలమలం లాఘవాదుత్పతంతః పాతంగాః పంగవజ్ఞాజితపవనజవా వాజినస్తే జగంతి येषां वीतान्यचिह्नो नयमपि वहतां मार्गमाख्यातिमेरा उज्जुन्नुद्दामदीप्तिद्युमणिमणिशिला वेदिका जातवेदाः क्लुष्टाः पृष्णेन सुपातैरतिनिकटतया दत्तदाहातिरेकैरेकाः क्रान्तकृत्स्नत्रिदिवपथः पृथुस्व्यासशोषाश्रमेण तीव्रोदन्वास्त्वरन्ता महितविहतये सप्तयः सप्तसप्तेरभ्यासाकाशगङ्गा जलसरलगला वाज्ञताग्रणा रभ्यासाकाशगङ्गा जलसरलगला वाग्नताग्राननावः मत्वान्यान् पार्श्वतोऽस्मान् स्फटिकमणिदृशदृष्टदेहा द्रवन्ति व्यस्ते हन्यस्तसञ्जेयमिति मृदुपदा पद्मरागोपलेषु सादृश्यादृश्यमूर्ति मरकतकटके क्लिष्टसूता सुमेरो मूर्धन्यावृत्तिलब्धद्रुतगतिरवता भ्रद्नवाहावळिर्वः हेलालोलुं वहन्ती विषधरदमनस्यग्रजेनावकृष्टा सर्वाहिन्याः सुदूरं जनितजवजया स्यन्दनस्य स्यदेना निर्व्याजं तापमाने हरितरुचि निजस्फीतफेना हितश्रीरश्रेयस्यस्य पङ्क्ति शमयतु यमुने वापरातापनीवः मार्गोपान्ते सुमेरो नुवति कृतनतो नाकधम्नां निकाये वीक्ष्य व्रीडावतीनां प्रतिकुहरमुखं किन्नरीणां मुखानि सूते सूयत्यपीषज्जडगति वहतां कन्धराग्रै र्वलब्धिर्वाहानां यस्य ताद्वः समहरेर्हेषितं कल्मषाणि ध्वन्वन्तो नीरदाळिर्निजरुचिहरिताः पार्श्वयोः पक्षतुल्यास्तालुत्थानैः कलीनैः खचितमुखरुचश्चोतता लोहितेन उड्डीयो वव्रजन्तो वियति जववसादर्कवाहाः क्रियासुः क्षेमं हेमाद्रिहृज्य द्रुमशिखर शिरश्रेणिशेखासुखावः अश्ववर्णनं सम्पन्नम् अथ अनूरुवर्णनम् प्रातः शैलाग्ररङ्गे रजनीयवनिकापायसं लक्ष्य लक्ष्मीर्विक्षिप्या पूर्वपुष्पाञ्जलिमुडुनिकरं श्रुत्रधारायमाणः यामेश्वं केष्विवाहनः कृतरुचिषु चतुर्ष्येव लब्धप्रतिष्ठामव्यत्रस्तावयन्वो जगदटनमहानाटिकां सूर्यसूतः आक्रान्त्यावाह्यमानं पशुमिव हरिणावाहको गृहोहरीणां भ्राम्यन्तरं पक्षपातात् जगति समरुचिः सर्वकर्मैकसाक्षी शत्रुं नेत्रश्रुतीनामवजयति वयो ज्येष्ठभावे समेऽपि स्तेम्नां धाम्नां निधिर्यः सभवदघनुदे नूतनस्पादनूरुः
दत्तार्घैर्दूरनम्रैर्वियति विनयतो वीक्षितसिद्धसाक्षी सानाच्यं सारथिर्भः सदसशतरुचे सातिरेकं करोतु आपीयप्रातरेव प्रततहिमपयस्यन्दिनीरिन्दुभानुर्यः काष्ठादीवनोऽग्रे जडित इव भृशं सेवते पृष्ठतोऽर्कम् मुञ्चन्रन्स्मिन्निनादौ दिनगमसमये संहरश्च स्वतन्त्र स्तोतप्रख्यातवीर्यो विरतहरिपदाक्रान्तिबद्धाभियोगः कालोत्कर्षाल्लघुत्वं प्रसवमधिपतो योजयस्न्योद्विजानं सेवाप्रीतेन पूष्णा ससम इव कृतस्रायतां सोरुणो वः तस्यामालतायाः परशुरिव तमोरण्यवह्नेरिवार्चिः प्राच्येवाग्रे ग्रहीतुं ग्रहदकुमुदवनम् प्राच्येवाग्रे ग्रहीतुं ग्रहकुमुदवनं द्रौगुदस्ताग्रहस्तः ऐक्यं भिन्दस्त्युभूम्नो रवधिरिव विधातेव विश्वप्रबोधम् वाहानां वो विनेता व्यपनयतु विपन्नामधामाधिपस्या पौरस्त्यस्तो यदत्तोः पवन इव पतत्पावकस्येव धूमो विश्वस्येवादिसर्गः प्रणव इव परं पावनो वेदरासे सञ्झानृत्योत्सवेच्छोरिव मदनरिपो नन्दिनान्दीनिनादः सौरस्याग्रे सुखं वो वितरतु विनतानन्दनस्यन्दनस्य पर्याप्तं तप्तचामी करकटकतटे श्लिष्टशीतेतरां सा वासीदत्स्यन्दना स्वा अस्वा अनुकृतिमरकते पद्मरागायमाणः वासीदस्यन्दना स्वानुकृति मरकते पद्मरागायमाणः यस्वोत्कर्षां विभूषां कुरुत इव कुलक्ष्माद्भृदीशस्य मेरोरेणांश्च नायदूरं गमयतु स गुरुः काद्रवे यद्रविद्विषो वः नीताश्च सप्तकक्षा इव नियमवशं व्यत्रकल्पप्रतोदस्तूर्णं द्वान्तस्य रासा वितरजन योत्सारिते दूरभाजी पूर्वं पृष्ठो रथस्य क्षितिभृदधिपति दर्शयन् स्त्रायताद्वस्त्रैलोक्यस्थानदानो त्यक्त दिवसपते प्राक्प्रतिहारपालः पाशानाशान्तपालात् अरुणवरुणतो माग्रहीः प्रग्रहार्थं तृष्णां कृष्णस्य चक्रे जिहिः नहि रथो याति मेनैकचक्रः योक्तुं युग्यं किमुच्चैश्रवमभिलषस्यष्टमं वृत्रशत्रो त्यक्तान्यापेक्षविश्वोपकृतिरिव द्युतिरिति रविशास्त्रीयं सौवताद्वहं त्यक्तान्यापेक्षविश्वोपकृतिरिति रविशास्त्रीयं सौवताद्वहम्
वज्रिज्ञातं विकासी क्षणकमलवनं भासिना भासि वह्ने तातं नत्वास्य पार्श्वा नयमहिषं राक्षसाः वीक्षितास्था सप्तींसिञ्च प्रचेतः पवनभज जपं वित्तवेदितस्त्वं वन्दे सर्वेति जल्पन् प्रतिदिशमधिपान् पातु पूष्णो गृहिणीर्वः नो मूर्च्छाच्छिन्नवाञ्छश्रमविवश वपुर्नैव नाप्यास्य शोषी पान्धः पज्येतराणि क्षपयतु भवतां भास्वतोऽग्रे सरस्सः यः संसृच्यस्त्रिलोकी मटति पटुतरे स्तप्यमानो मयूखैराराधारामरेखामिव हरितमणिश्यामलाम् अश्वपङ्क्तिं सीदन्तोन्निमज्जडखुरमुसला स्पैकते नाकनद्याः स्कन्दन्तः कन्दराळी कनकशिखरिणो मेखलासु स्खलन्तः दूरं दूर्वास्थलोत्कामरकदद्रुपदि स्तास्नवो यन्नयाताः पूष्णोऽस्याः पूरयन्यत्तवदतु जवनैः हुङ्कृते नाग्रगो नः अनुरुवर्णनं सम्पूर्णम् अधरधवर्णनं पीनोरः प्रेरिताभ्रैश्चरमुखुरपुटाग्रस्थितैः पातरद्रावा दीर्घागैरुदस्तो हरिभिरपगता सङ्गनिःशब्दचक्रः उत्तानारूरुमूर्धा वनति हठभवद्वित्प्रतीपप्रणाशः प्राह्णे श्रेयो विधत्तां सवितुरवतरस्न्योमवीधिं व्रतो वः ध्वान्तौ मध्वंसदीक्षा निधिगुरुवहता प्राक्सहस्रं कराणाम् आर्यम्णायोगरीयः पदमतुलमुपानीयता ध्यासनेन सस्रान्तानां नितारं तरभरमिव मरुतामक्षमाणां विसोढुं स्कन्दं व्रजन्वो वृजिनविहतये भास्वतस्यन्दनोऽस्तु योक्तृभूतान् रथस्य ग्रसितुमिव पुरोदन्धशोकान्धधानो द्वेधा व्यस्ताम्बुवाहावलिविहित बृहत्पक्षविक्षेपशोभः सावित्र्यस्यन्दनोऽसौ निरतिशयगणिप्रीणितानूरुरेणः क्षेपीयो योगरुत्मानिव हरतु हरीच्छाविधेयप्रचारः एकाहेवैव दीर्घां त्रिभुवनपदवीं लङ्घयन्यो लघिष्ठः पृष्ठे मेरोर्गरीयान् दलितं मणिदृशा पिंशञ्चिरांसि विश्वस्येवोपरिष्टादपि च पुनरथस्तादिवास्ताद्रिमूर्ध्नि भ्रद्नस्याव्याप्त एवं दुरधिगमस्परिस्पन्दनः स्यन्दनो वः दूर्ध्वस्ताग्रग्रहाणि ध्वजपटपवनान्दोलितेन्दूनि दूरं राहोग्रासाभिलाषादनुसरति पुनर्दत्तचक्रव्यधानि श्रान्तासस्वासहेलाधुकविबुधधुनि निर्घरां भासि भद्रं देयासुर्वोदवीयो दिवि दिवसपते स्यन्दनप्रस्थितानि अक्षेरक्षां निबध्य प्रतिशरवलयै योजयन्त्यो युगाग्रं धूस्तम्भे दत्तधूपः प्रहितसुमनसो गोचरे कूबरस्य चर्चां चक्रेरदधत्यो मलयजरजसा सिद्धवज्रस्त्रिसञ्झं वन्दन्ते यञ्जुमार्गे
सनुदतु दुरितान्यं सुमच्चन्दनो वः। उत्कीर्णस्वर्णरेणुद्रुतखुरदलिता पार्श्वयोः क्रमनिखिलमिलन्निम्नाभरेण मेरोर्मूर्धन्यघं वो विघटयतु रवेरेतवीधिरथस्य श्मोष्मोदक्ताम्बुरिक्तप्रकटितपुलिनोद्धूसरा स्वर्धुनीवा नन्तुं न कालयानामनिशमुवयतां पद्धतिः पङ्क्तिरेवाक्षोदो नक्षत्ररासेरकृश रयमिळश्चक्रपिष्टस्य धूलिः हेषाह्रादो हरीणां सुरशिखरिदरी पूरयन्नेमिनादो यस्याव्यात्तिप्रभानो सदि विभुधि विधाय व्यक्तचिह्नो रथो वः। निस्सन्धानां विमानावळिविततदिवारिदेवबृन्दारकाणां बृन्दैरानन्दसान्द्रोज्जममपि वहतां विन्दतां वन्दितुं नो मन्दाकिन्याममन्दः पुलिनभृति मृदुर्मन्दिरे मन्दिराभे मन्दारैर्मण्डितारां दिनकृस्यन्दनस्तान्मुदेवा चक्रीचक्रारपङ्क्तिं हरिरचनहरीन्दूर्झटिर्दूर्ध्वजान्ता नक्षं नक्षत्रनाथो अरुणमपि वरुणः कुबराग्रः कुबेरः रंहः सङ्घः सुराणां जगदुपकृतये नित्ययुक्तस्य यस्य सौतिप्रतिप्रसन्नोऽन्वः महिमरुचे सोवताच्चन्दनो वः। नेत्राहीनेन मूले विहितपरिकरसिद्धसाध्यैर्मरुद्भिः पादोपान्ते स्तुतोलं बलिहरिरभसा कर्षणाद्बद्धवेगः भ्राम्यन्व्योमाम्बुरासाव शिशिरकिरणश्चन्दनः सन्ततं वो दिस्याल्लक्ष्मीमतुल्या मतुलितमहिमेवावरो मन्दिराद्रिः। रथवर्णनं सम्पूर्णम्। ॐ सूर्याय नमः।